ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकं 16 श्लोका 7। सम्मोहनाय मिलिता सम्मोहनाय मिलिता मदन आदयः ते मदन आदयः ते मदनादयस्ते मदनादयस्ते सम्मोहनाय मिलिता मदनाय दस्ते सम्मोहनाय मिलिता मदनाय दस्ते त्वत् दासिका परिमलैः त्वत् दासिका परिमलैः त्वत् दासिका परिमलैः त्वत् दासिका परिमलैः किल मोहम् आपुः किल मोहम् आपुः किल मोहमापुः किल मोहमापुः त्वद्दासिका परिमलैः किल मोहमापुः त्वद्दासिका परिमलैः किल मोहमापुः सम्मोहनाय मिलिता मदनाय दस्ते त्वद्दासिका परिमलैः किल मोहमापुः सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमलैः किल मोहमापुः दत्तां त्वया च दत्तां त्वया च दत्तां त्वया च दत्तां त्वया च जगृहुः त्रपया एव जगृहुः त्रपया एव जगृहुस्त्रपयैव जगृहुस्त्रपयैव सर्व सर्व दत्तां त्वया च जगृहुस्त्रपयैव सर्व दत्तां त्वया च जगृहुस्त्रपयैव सर्व स्ववर्वासि स्ववर्वासि गर्वशमनीं गर्वशमनीं स्ववर्वासि गर्वशमनीं स्ववर्वासि गर्वशमनीं पुनः उर्वशीं तां पुनः उर्वशीं तां पुनरुर्वशीं तां पुनरुर्वशीं तां स्ववर्वासि गर्वशमनीं पुनरुर्वशीं तां स्ववर्वासि गर्वशमनीं पुनरुर्वशीं ताम् दत्तां त्वया च जगृहुस्त्रपयैव सर्व स्ववर्वासि गर्वशमनीं पुनरुर्वशीं ताम् दत्तां त्वया च जगृहुस्त्रपयैव सर्व स्ववर्वासि गर्वशमनीं पुनरुर्वशीं ताम् सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमलैः किल मोहमापुः सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमलैः किल मोहमापुः दत्तां त्वया च जगृहुस्त्रपयैव सर्व स्ववर्वासि गर्वशमनीं पुनरुर्वशीं ताम् दत्तां त्वया च जगृहुस्त्रपयैव सर्व स्ववर्वासि गर्वशमनीं पुनरुर्वशीं ताम् सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमलैः किल मोहमापुः दत्तां त्वया च जगृहुस्त्रपयैव सर्व स्ववर्वासि गर्वशमनीं पुनरुर्वशीं ताम् सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमलैः किल मोहमापुः दत्तां त्वया च जगृहुस्त्रपयैव सर्व स्ववर्वासि गर्वशमनीं पुनरुर्वशीं ताम् सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमलैः किल मोहमापुः दत्तां त्वया च जगृहुस्त्रपयैव सर्व स्वर्वासि गर्वशमनीं पुनरुर्वशीं ताम् सम्मोहनाय मिलिता मदनाय दस्ते त्वद्दासिका परिमलैः किल मोहमापुः दत्तां त्वया च जगृहुस्त्रपयैव सर्व स्वर्वासि गर्वशमनीं पुनरुर्वशीं ताम्